सुदातो अप्यरिषरोचान् भूमिमधपुरा यत्पुरुषेण सदथा कविता विकल्पयन् मुखं किमस्य गोबाहुर्बाहुर्बाध उच्यते ब्रह्माणस्य मुखमासीत् बाहुराजन्यकृता क्षुद्रारजायत चन्द्रमामसुदातो जभ्योसूर्यजायत मुखाग्निर्दाग्निश्च प्राणतवायुरजायत नाभ्य आसीदन्तरिक्षोऽसमदासमवर्तत सभ्यं भूमिति सत्रा तथा लोकागं अकल्पयन् वेदाहवन्तपुर्गं आदित्यवर्णतमसत्तुपारे सर्वाणि रूपाणि विचित्रधीरानामानि वृतानि विपदप्रभाति धाता पुरता देवदारहार सत्रप्रभेदन विद्वान् त्वमेव विद्वानमृतय भवति नैन पन्थायनाय विद्यते यज्ञेन यज्ञावयजन्त देवाः तानि धर्माणि प्रथमन्यासन देहनागमहिमान शतं यत्र पूर्वे साध्यासन्ति देवाः। हस्ते पुष्पाञ्जलि गृहीत्वा ॐ विघ्नेश्वराय वरदाय सुरप्रियाय लम्बोदराय सकलाय जगद्धिताय नागाननाय सुतिजज्ञ विभूषिताय प्रभुगौरीसुताय वरदाय नमो नमस्ते। हे जगन्नाथ।